परमजी शक्तितः 2023 नवंबर मासः सफलः अभवत्। अत एव मासिक परम निवेदनः। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। नवंबर मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा। अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवाय प्रचारे अपि व्ययः भविष्यति। ऋणं मुक्तं कुरु। धनेन प्रगति कृत्वा अपि अहं परमजी सन्मुखे, सर्वेषां पितृवाय कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यामि। चार्टर्ड अकाउण्टण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पितृवाय कक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। नवंबर मासे यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु, यशः ददातु। अहम् अति उत्तम पितृवाय अभियानकः भवितुम् इच्छामि। मिशन पितृवाय कैलेंडर। प्रत्येक गृहे अंतर्गत अहं सप्ताहे एकतः 10 घण्टापर्यन्तं मम क्षेत्रे प्रत्येकं गृहे पितृवाय कैलेंडर तथा गुड्लक पत्रकार्ड प्रदास्यामि। अहं प्रति बुधवासरे मासस्य अन्तिमदिने च मम अभियानकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि, पितृवाय शक्त्या अधिकं सस्यं भविष्यति, पशूनां दुग्धस्य वृद्धिः भविष्यति, गुणवत्ता वर्धते, महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थं साहसं ददातु। पितृवाय इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवायकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। नवंबर मासे हेमन्त ऋतुः। अस्मिन् ऋतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधकशक्तिः च वर्धते। शीत, मलेरिया, डेंगू आदि रोगेण पीडिताः न भवेयुः। यदि रोगः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय कक्षायां भागं गृह्णात्। मनः च मम कृते, पितृवाय कृते सुखी कुरु। अहं नित्यं परम योगं करिष्यामि। प्रतिदिनं 3 वारं नित्यपरम योगं, 3 वारं विशेष परम योगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् अपसारयतु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान्, उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिक कार्यमपि कर्तव्यं। शुक्रवासरे परमजी ध्यान कक्षायां भागं गृह्णामि। नवंबर मासे पितृवाय इत्यस्य तार्किक प्रचारार्थं विशेष बुद्धिं शक्तिं च ददातु। अहं जनान् वक्ष्यामि, भवतः ईश्वरे धर्मे विश्वासं कुर्वन्तः भवन्तु। परन्तु पितृवाय इत्यस्य शक्तीनां यत्किमपि लम्बितं कार्यं सम्पन्नं भविष्यति। रोगाः राहतं प्राप्नुयुः, आयः च वर्धते।
दैनिक ऑनलाइन P3Y कक्षायां भागं गृह्णन्ति एव राष्ट्रव्यापी अहं सम्पूर्णविश्वे विपत्तिग्रस्तानां जनानां कृते गुड्लक् पप्र कार्ड् प्रदास्यामि तथा च पप्र परमयोगं पाठयिष्यामि। अहं जनान् P3Y इत्यस्य 3 महान् सूत्राणि वदन एव भविष्यति। एकं सत्यं P3Y कार्याणि सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् P3Y शक्तिः न चलिता। 2 पात्रता प्रामाणिकता आज्ञापालन वीरता। हसन भव मां हसन भवः P3Y कक्षासु उपस्थिताः भवन्तु उमरगामं गच्छन्तु। 3 जयघोष उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। अनावश्यकं मया क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति उत्तमाः भवन्ति तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु उत्तमं संगतिं प्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। P3Y शिक्षयतु। अहं कुशलं छात्रं प्रतिदिनं परं निवेदनं पाठयिष्यामि। परं विद्यामन्त्रदीक्षां च प्रदास्यामि। गृहे धनं वृद्धिहेतु परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। P3Y गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः शत्रुस्य दुष्टदृष्टिः हानिकारकसङ्गतिः ऊर्ध्ववायुः भूताः आर्थिकसमस्याः दुर्घटना अग्निः भूकम्पः तूफानः प्राकृतिकविपत्तिः नकारात्मकविचाराः इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। इदम् उमरगाम PDME यात्रा कक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। गम्भीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। उमरगामे परञ्जीनां PDME शक्ति कुम्भशक्ति स्थापितः अस्ति। उमरगाम P3Y केन्द्रं गत्वा इच्छा शीघ्रं पूर्णा भवति। उमरगाम PDME अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसारं यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्रा कक्षा नवंबर 19 रविवासरे प्रातः 9 वादने समुद्रतट पितृशान्ति परमयोग प्रातः 10 वादने PDME केन्द्र कक्षा उमरगाम P3Y केन्द्र आगन्तु। मोबाइल +91 8849969887 सूचयिष्यति। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सवान् वर्गप्रेमेण आचरिष्यामि। P3Y छात्रवर्ग नवंबर 5 धनत्रयोदशी नवंबर 10 मासिक शिवरात्रि तथा कालिका चतुर्दशी नवंबर 11 अमावस तथा दीपावली तथा डॉक्टर अजित दीक्षा दिन P3Y शाखा केंद्र जहांगीरपुरा स्थापना दिन उत्सव कक्षा नवंबर 2 गुजराती नवसंवत प्रारंभ तथा भाईदूज नवंबर 14 लाभ पंचमी नवंबर 18 देव दीपावली नवंबर 27 P3Y प्रश्नोत्तरं डॉक्टर अजितः यूट्यूबे 2-3 मिनिट् यावत् वीडियो मध्ये जनानां प्रश्नानाम् उत्तरं दत्तवान् अस्ति। अहं तत् पश्यामि। अक्टोबर मासे अनिताबेन विजयभाई जिनलबेन च वडोदरा नगरे
सुव्यवस्थितं पितृवायुप्रचारयात्रायाः आयोजनं कृतवन्तौ। अमीक्षामाता हंसाबेन तेजलबेन च उत्तमं प्रचारं कृतवन्तः। वडोदरातः पितृवायुकार्यकर्तृभिः सह अपि उत्तमं प्रचारं कृतवन्तः। अहं स्वक्षेत्रे 2 5 दिवसपर्यन्तः पितृवायुप्रचारयात्राः अपि आयोजनं करिष्यामि। डॉक्टर हसमुख, पंकजभाई, अंबालालभाई, नगीनभाई एकेकम् उमरगामे निवसति स्म। अहमपि सुविधानुसारं कतिपयदिनानि उमरगाम नगरे एव तिष्ठामि। नवंबर मासस्य प्रारब्धे परमजि भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् अस्य मासिकस्य परम निवेदनस्य बहुधा प्रचारं करिष्यामि। अहम् अस्मिन् मासे उत्तमं कार्यं करिष्यामि। पितृवायुकर्मचारिणां सेवां करिष्यामि। तेषां सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। पितृवायुकेन्द्रं स्वच्छं च स्थापयिष्यामि। वर्तमानसमये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थम्, आनन्दितं, शक्तिशालीं, शूरं च कुरु। पितृवायु इत्यस्य शक्तीनां मम नवंबर मासः उत्तमः आसीत्। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजित मोबाइल +918160711859 संपर्कं करिष्यति। पप्रवादसम् इच्छापूर्णता एव अहं परमजि प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यामि अथवा परमजि 1 लीटरं जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा अभवत् तदा अहम् एकं नूतनव्यक्तिं कृते गुड्लक् पप्रकार्ड् प्रदास्यामि। पितृवायु कैलेण्डरस्य विषये सूचनां दास्यति। एकम् ऑनलाइन पितृवायुकक्षायां भागं गृह्यात्। पितृवायु वेबसाइट p3ythf.com इति स्थानं गमिष्यति। मम चमत्कारिकं पितृवायु अनुभवं वाट्सएप द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। मम गृहे पितृवायु परमज्ञानपत्रिका वितरिता भविष्यति इति मासिक परम निवेदन तस्य फलं च परमजि भवद्भ्यः अर्पणम्।